बाते गिंटे गिंटे शितारिषतो दध्ना स्नापयामि शुक्रमहि ज्योतिर्हि तेजोषि देवो वस्सवितोत्मनः स्वच्छत्रेण पवित्रेण वसो सूर्यः सरस्वतिः आज्येन स्नापयामि దాంట్లో అద్దుకోండి मधुवातारतायते मधुपत्को मधुवातारतायते मधुक्षरन्ते हिन्दवहामाद्वीर्न सन्तोषदेहे मदनक्तमतोषे मधुवत्पात्मगुंडुकाय मधुद्यौरस्तनः पिता मधुमानो मधुना स्नापयामि అది కాదు स्वादुपमश्वदिव्याय सवेत्मान्ये स्वादुर्मित्राय वरुणाय वायवे बृहस्पते मृगमागुंसाभ्यः शर्करया स्नापयामि ओम या फलनीर्या आफला पुष्पायाश्च पुष्पणे बृहस्पतिसूता स्नानो मञ्जुगुंतकुमसः फलोदकेन स्नापयामि आपोषिष्ठावत्सलनील टङ्कनिलो सुकट्ला स्थानवोच्छेददातना महीर्णाय शक्यसे यवश्यगतदोरसः तस्य पादे देहनः गतिरिव मात्रा स्मरणमामावै कुबरीन मध्यలో పెట్టేసేట్ల మంటపంలో महागण आदित्यादिनवग्रह देवताभ्यो पंचामृत स्नानानन्तरं सिद्धोदक स्नानं समर्पयामि गन्धद्वारां दुरादर्शां नित्यपुष्टां गणेशेश्वरीकं सर्वभूतानां तादिकोपक्वये श्रीगन्धां धारयामि गन्धमध्ये कपूव कुङ्कुममध्ये मूलमध्ये वेदित सकलाभरणार्थं पुष्पैः पूजयामि ओम सूर्यग्रहाय नमः ओम चंद्रग्रहाय नमः ओम बुधग्रहाय नमः ओम बृहस्पतिग्रहाय नमः ओम शुक्रग्रहाय नमः ओम शनेश्वरग्रहाय नमः ओम राहुग्रहाय नमः ओम केतुग्रहाय नमः ओम आदित्यादि नवग्रह देवताभ्यो नमः नानाविध दिव्य परिमल पत्र पुष्प गंध अक्षतान् समर्पयामि अथ नैवेद्यम् ओम भोर्भवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सच्चिन्वत्तेन परिषिञ्चयामि अमृतोपस्तन्नाशे स्वाहा ओम प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ओम तदा भागं तात्कालिक नारिकेलगन्धत्वया निवेदन कदलीफलान् निवेदन राणीफलान् काश्मीरफलान् मधुरफलान् श्रीफलान् सुवर्णपुष्पताम्बूल दक्षिणान् समर्पयामि मध्ये मध्ये पानीयं समर्पयामि अथ नीराजनं हिरण्यपात्रं पूर्णदाये भव्योदाये एकदा ब्रह्मणोपहरति एकदैव यजमान आयुष्तेजोदधाति आदित्यादिनवग्रह देवताभ्यो नमः नीराजनं समर्पयामि नीराजनानन्तरम् आचमनीयं समर्पयामि नमस्करोमि तोडतुम अक्कने अक्कने अधिदेवता प्रत्यधिदेवता साहित्यादि नवग्रह देवता प्रसाद सिद्धिरस्तु अदा इंद्रादि अष्टदिक्पालक पूजा स्वामी చెప్పినప్పుడు అక్కడ కొబ్బరి గిన్నెల్లో అక్షతలు వేసి నమస్కారం ओम इंद्रं वो विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु देवः साङ्गं सवायुधं सवाहनं ससज्ञी पत्नीपुत्रपरिवारं प्राग्दिग्भागे इंद्रं दिक्पालकमावाहयामि स्थापयामि पूजयामि ओम अग्निं दोतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुभृत्वं साङ्गं सवायुधं सवाहनं ससज्ञी पत्नीपुत्रपरिवारसमेतम् आग्नेय दिग्भागे अग्निं दिक्पालकमावाहयामि स्थापयामि पूजयामि ओम यमाय सोमगुं सुनुता यमाय जुहुता हविः यमयं हयज्ञो यज्ञं दोतो अनकृतः साङ्गं सवायुधं सवाहनं ससज्ञी पत्नीपुत्रपराशूलं दक्षिण दिग्भागे यमं दिक्पालकमावाहयामि स्थापयामि पूजयामि शान्तिराजत्रिके नमस्कारः ओम मोषणः साङ्गं सवायुधं सवाहनं सशक्ति मत्यपुत्र परिवार समेतं नैऋति दिग्भागे निरुतिं दिक्पालकमावाहयामि स्थापयामि पूजयामि ओम इमं मे वर्णश्रुतिः वामच्या च वृणया वामवस्त्राचके साङ्गं सायुधं सवाहनं सशक्ति मत्यपुत्र परिवार समेतं पश्चिम दिग्भागे वर्णं दिक्पालकमावाहयामि स्थापयामि पूजयामि ओम ओम त ओम तवा वाय तवयावृतस्पदे वृतस्वद्भूता अवां च वृणीमहे साङ्गं सवायुधं सवाहनं सशक्तिपत्निपुत्रवरं वायुदिग्भागे वायुं दिक्पालकमावाहयामि स्थापयामि पूजयामि ओम सोमो धेनुकं सोमो अर्वन्तमासं सोमो वीरं कर्मं ददातु
साधन्यं विरन्तं समेयं मित्रश्रवणं यो ददातस्मै साङ्गं दवाय सुखाभं पत्नीपुत्रपरिसमायतं कुबेरं दिक्कुत्तरदिग्भागे कुबेर दिक्कालकपावाहयामि स्थापयामि पूजयामि ओम तमीशानां जगदस्तु तस्मितं धियं जन्म मनसे हवामहे वयं भूषाणो यथा वेदान्तये साङ्गं सायुधं समानं ससग्निं पत्नीपुत्रपरे ईशान्यदिग्भागे ईशानदिक्पालकपावाहयामि स्थापयामि पूजयामि అనయా ఇంద్రాదిష్టే అష్టదిక్పాలకదేవతాభ్యో నానావిధ దివ్య అమ్మకు వెనక కూర్చోపో అమ్మకడికి వెనక కూర్చోపో పోయి ఈనాడు పంపించేపా వాళ్ళ డాడీ ఇక్కడ పంపించి ఇటు పోరా రూపో యం ప్రతికుష్యతాం దుఃఖమాగ్రాపయామి అక్కడే